श्रीगणेशाय नमः। श्रीहनुमते नमः। एकादशमुख हनुमत्कवचम्। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम्। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य शनन्दनऋषिस्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरये। ॐ स्फ्रें बीजं शक्तिधिक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थस्य कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रंसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधर पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धितलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामा व्याख्यगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौर्वेयां पातु मां सदा। क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधे। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा
एकादशमुखस्यैतद् गेप्य वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकम् पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनम् स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेत् शुद्धात्मको नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठान्नायुष्ममाप्नुयात् क्रमादेकादशादेव मावर्तनजपात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षि तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदाश्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम् सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य शनन्दनऋषिस्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरये ॐ स्फें बीजं शक्तिधिक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थस्य कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रंसौं बीजमयो मध्यं पातु लङ्काविदाहकः
ह्रीं बीजधर पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धितलन्धनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामा व्याख्यगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौर्वेयां पातु मां सदा। क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गेप्य वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकम्। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनम्। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठान्नायुष्ममाप्नुयात्। क्रमादेकादशादेव मावर्तनजपात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षि तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदाश्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं। वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहत् चतुराननभासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम्। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य शनन्दनऋषिस्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता।
छन्दोनुष्टुप् समाख्यातं बीजं वायुषुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरये ॐ स्फें बीजं शक्तिधिक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थस्य कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रंसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधर पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धितलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामा व्याख्यगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौर्वेयां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् कीर्त्य वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनम् स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते ४० सहस्राणि पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठान्नायुष्ममाप्नुयात् क्रमादेकादशादेव मा वर्तनजपात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षि तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदाश्वभरत् लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं
कन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम् सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य शनन्दनऋषिस्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधिक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थस्य कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रंसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधर पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धितलन्धनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामा व्याख्यगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौर्वेयां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधे ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसन्धविमर्दनम् स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्
एतत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। 2 वा 3 वा पठान्नायुष्ममाप्नुयात्। क्रमादेकादशादेव मा वर्तनजपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षि तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदाश्वभरतु। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य 11मुखात्मनः। इत्येवं कवचं श्रुत्वा प्रियायाः प्रश्रयान्वितं। वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहत् चतुराननभासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम्। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य शनन्दनऋषिस्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधिक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थस्य कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रंसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधर पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धितलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः।
आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामा व्याख्यगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौर्वेयां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधे ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गेप्य वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकम् पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनम् स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते ४० सहस्राणि पठेत् शुद्धात्मको नरः एकवारं पठेत् नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठान्नायुष्ममाप्नुयात् क्रमादेकादशादेव मावर्तनजपात् सुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षि तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदाश्वभर्तुः।